श्री कार्त्तिकेयपञ्चकम् विमलनिजपदाब्जं वेदवेदान्तवेद्यं मम कुलगुरुनाथं वाद्यगानप्रमोदं रमणसुगुणजालं जनुत कमलजनुतपादं कार्तिकेयं नमामि शिवशरवणजातं शैवयोगप्रभावम् भवहितगुरुनाथं भक्तबृन्दप्रमोदं नवरसमृदुपादं नाथह्रीङ्काररूपं कवनमधुरसारं कार्त्तिकेयं भजामि पाकारातिसुतामुकाब्जमधुपं बालेन्दुमौळीश्वरं लोकानुग्रहकारणं शिवसुतं लोकेशतत्त्वप्रदम् चन्द्रसमानचारुवदनम् रम्भोरुवल्लीश्वरम् ह्रीङ्कारप्रणवस्वरूपलहरिम् श्रीकार्तिकेयं भजे महादेवाज्जातम् शरवणभवम् मन्त्रशरभम् महत्तत्त्वानन्दम् परमलहरिमन्त्रमधुरम् महादेवातीतम् सुरगणयुतं मन्त्रवरदम् गुहं वल्लीनाथं मम हृदि भजे गृध्रगिरीशं नित्याकारं निखिलवरदं निर्मलं ब्रह्मतत्त्वं नित्यं देव्यैर्विनुतचरणं निर्विकल्पादियोगं नित्यानन्दं निगमविदितं निर्गुणं देवदेवं नित्यं वन्दे मम गुरुवरं निर्ममं कार्तिकेयम् पञ्चकम् कार्तिकेयस्य यः पटेच्छुणुयादपि कार्तिकेयप्रसादात् सर्वाभीष्टमवाप्नुयात् इति श्रीकार्तिकेयपञ्चकम्